पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदा योपाम् आयतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेदा आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेदा योपाम् आयतनं वेदा आयतनवान् भवति वायोर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदा आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेदा योपाम् आयतनं वेदा आयतनवान् भवति असौ वै तपन्नापामायतनम् आयतनवान् भवति यो मुष्यतपत आव्यतनं वेदा आयतनवान् भवति आपो वा अमुष्यतपन आयतनम् आयतनवान् भवति य एवं वेदा योपाम् आयतनं वेदा आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यः चन्द्रमस्य आयतनं वेदा आयतनवान् भवति आपो वै चन्द्रमस्य आयतनम् आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदा आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति
पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनं वेद आयतनवान् भवति य एवं वेद योऽस्फुटावां प्रतिष्ठितं वेद प्रत्येव तिष्ठति ॐ शान्ति शान्ति शान्तिः।